सत्तपुरी शहरात महादेव मंदिर पशुपतीनाथ मंदिर गॅस एजन्सी रोड इथे जप अनुष्ठान सुरू होत आहे आज महाराज असतील जोशी काका आणि वाजे महाराज यांच्या हस्ते आज प्रारंभ होत आहे आठ ते बारापर्यंत हा जप अनुष्ठान कार्यक्रम राहील आणि सकाळचं दृश्य आहे पशुपतीनाथ मंदिरातील तरी सर्व भाविकांनी श्रवणाचा लाभ घेण्यासाठी अवश्य या यावेळी ही यावे। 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 सर्वांकडून विनंती होत आहे पशुतिना पशुपतिनाथ महादेव मंदिर ओम महा द्रमकमे सुगंधम पुषुवर्धन गुर्वाकमेव बंदना मृत्योर्मुखी यमृता ओम द्रमकमे सुगंधम पुष्युवर्धन उर्वाुकमी बंधना मृत्योर्मुक्षीमृता ओं ब्रह्मके सुगंधम पुषिवर्धन उर्बारुकमी बंदना मृत्योर्मुक्षीमृता ओम ब्रमकमहे सुगंधम पुषिवर्धना उुकमी बंधना मृत्योर्मुक्षी ओं ब्रह्मके सुगंधम पुषिवर्धना उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी यमामृतान् ॐ द्रह्मकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी यमामृतान् ॐ ब्रह्मकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षी यमामृतान् ॐ ब्रह्मकम् यजामहे सुगन्धम् पुष्टिवर्धनाम् उर्वारुकमेव वन्धनान् नृत्योर्मुक्षीयमामृता ॐ ब्रह्मकम् यजामहे सुगन्धम् पुष्टिवर्धनाम् उर्वारुकमेव वन्धनान् नृत्योर्मुक्षीयमामृता ॐ ब्रह्मकम् यजामहे सुगन्धम् पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता ॐ ब्रह्मकं यजामहे सुगन्धम् पुष्टिवर्धनाम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृता ॐ नकं यजामहे सुगन्धम् पुष्टिवर्धनाम् उर्वारुकमिव बन्धना मृत्योर्मक्षीयमामृताम् ॐ ब्रह्मकं यजामहे सुगन्धं पुष्टिवर्धनाम् उर्वारुकमेव बन्धनां मृत्युमुक्षीयमामृता ॐ ब्रह्मकं यजामहे सुगन्धं पुष्टिवर्धनाम् उर्वारुकमेव बन्धनं मृत्योर्मक्षीयमामृता ॐ ब्रह्मकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृताम् ॐ ब्रह्मकम् यजामहे सुगन्धम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताम् ॐ ब्रह्मकम् यजामहे सुगन्धम् पुष्टिवर्धनम् उर्वारुकमेव बन्धनान् मृत्योर्मुक्षीयमामृताम् ॐ ब्रह्म यजामहे सुगन्धं